देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणावधूतविमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीनाबरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाध्यष्टसिद्धिदं। किमत्र ब्रह्मनाथकेन देवी प्रत्यक्षदायकं तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्मीस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहर ब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदा शक्तिभिः। सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्धमह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम्। अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं। पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां बिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं शकलमाल्याम्बरां श्रियं भास्करी बिल्वनीलयां वरारोहां यशस्विनीं वसुन्धरामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां। देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं। सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाब्दुद्विमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीनाबरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाध्यष्टसिद्धिदं किमत्र बृहनाथकेन देवी प्रत्यक्षदायकं तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्म्यस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहर ब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्धमह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां बिन्दुशीतलां आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं सकलमाल्याम्बरां श्रियं भास्करी बिल्वनीलयां वरारोहां यशस्विनीं वसुन्धरामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां। देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाब्दुद्विमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीनाबरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाध्यष्टसिद्धिदं किमत्र बृहनाथकेन देवी प्रत्यक्षदायकं तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्मीस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहर ब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्धमह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां बिन्दुशीतलां आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं शकलमाल्याम्बरां श्रियं भास्करी बिल्बनीलयां वरारोहां यशस्विनीं वसुन्धरामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां। देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणावधूतविमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीनावरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाध्यष्टसिद्धिदं किमत्र ब्रह्मनाथकेन देवी प्रत्यक्षदायकं तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्मीस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्धमह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपाम् इन्दिरां बिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं शकलमाल्याम्बरां श्रियं भास्करी बिल्वनीलयां वरारोहां यशस्विनीं वसुन्धरामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां। देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणावधूतविमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीनां वरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाध्यष्टसिद्धिदं किमत्र बृहनाथकेन देवी प्रत्यक्षदायकं तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्मीस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्ध मह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम्। आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम्। अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं। पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां। पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं। चतुर्भुजां चन्द्ररूपां इन्दिरां बिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शकलमाल्याम्बरां श्रियं। भास्करी बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां। नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां। देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणावधूतविमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीना वरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाध्यष्टसिद्धिदं। किमत्र ब्रह्मनाथकेन देवी प्रत्यक्षदायकं तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्मीस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहर ब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्म निधिभिः सदा शक्तिभिः। सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्ध मह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम्। आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां बिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं सकलमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां। देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणावधूतविमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीनां वरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाध्यष्टसिद्धिदं किमत्र बहुनात्केन देवी प्रत्यक्षदायकं तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्मीस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहर ब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्ध मह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं। पद्मनाभप्रियां रमां। पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां बिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं शकलमाल्याम्बरां श्रियं भास्करी बिल्बनीलयां वरारोहां यशस्विनीं वसुन्धरामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां। देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाब्दुत्मिमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीना वरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाध्यष्टसिद्धिदं किमत्र ब्रह्मणात्केन देवी प्रत्यक्षदायकं तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्मीस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहर ब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्धमह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां बिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं। तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं शकलमाल्याम्बरां श्रियं भास्करी बिल्बनीलयां वरारोहां यशस्विनीं वसुन्धारामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां। देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणावधूतविमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीनावरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाध्यष्टसिद्धिदं। किमत्र बहुनात्केन देवी प्रत्यक्षदायकं तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्मीस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्धमह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां बिन्दुशीतलां आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं शकलमाल्याम्बरां श्रियं भास्करी बिल्बनीलयां वरारोहां यशस्विनीं वसुन्धारामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां। देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणावधूतविमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीनाबरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाध्यष्टसिद्धिदं। किमत्र ब्रह्मनाथकेन देवी प्रत्यक्षदायकं तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्मीस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहर ब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदा शक्तिभिः। सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्धमह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम्। अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं। पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां। पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं। चतुर्भुजां चन्द्ररूपां इन्दिरां बिन्दुशीतलां आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं सकलमाल्याम्बरां श्रियं। भास्करी बिल्वनीलयां वरारोहां यशस्विनीं वसुन्धरामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां। देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाब्दुत्मिमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीना वरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाध्यष्टसिद्धिदं किमत्र ब्रह्मणात्केन देवी प्रत्यक्षदायकं तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्मीस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहर ब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्ध मह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां बिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं शकलमाल्याम्बरां श्रियं भास्करी बिल्वनीलयां वरारोहां यशस्विनीं वसुन्धरामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां। देव्य उवाच। देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाब्दुत्मिमुक्तिदं राजवश्यकरं दिव्यं गुह्यादगुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिं कलास्पदं पद्म्यादीना वरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाध्यष्टसिद्धिदं किमत्र ब्रह्मणात्केन देवी प्रत्यक्षदायकं। तव प्रीत्याज्ञ वक्ष्यामि समाहितमनुशृणु। अष्टोत्तरशतस्यास महालक्ष्म्यस्तु देवता क्लीं बीज पद्मिकयुक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः कारन्यासः स इत्यादि प्रकीर्तितः। वन्दे पद्माकरां प्रश्न वन्दनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगौणनानाविध्ये भूषितां भक्ताभीष्टफलं प्रदां हरिहर ब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतराङ्कशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्ध मह्यमा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधा धन्यां हिरण्ययी लक्ष्मी नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधा वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रिया पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवन्दनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां बिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं सकलमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदारङ्गा हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां।